मार्गहस्तपदसेवनैः विमुखारं किमन्तं धीः सेवते। ॐ उग्रतराय विद्महे शवारूढाय धीमहि तन्नो देवीः प्रचोदयात्। ॐ उग्रताराय स्वाहा। उग्रताराय स्वाहा। उग्रताराय स्वाहा। उग्रताराय स्वाहा। उग्रताराय स्वाहा। इदं उग्रताराय तदं कौलाब्धिं विनियोगः। ॐ अस्य श्री कमलात्मिका मन्त्रस्य भृगुऋषिः निवृतछन्दः श्री देवता श्रीं बीजं ह्रीं शक्तिः ऐं कीलकं कमलाम्बुजायं विनियोगः। वन्दे लक्ष्मीपरशिवमया सुन्दरां तेजरूपः कनकवसनां सरभूषोराङ्गीं देविदापुरं कनककलशं हेमपद्मं दधारम् आद्याशक्तिं सकलधरिणीं विष्णुमामां ॐ ऐं ह्रीं श्रीं क्लीं हंसोदयपुरुषे नमः। ॐ कमलाय विद्महे सुखप्रदाय धीमहि तन्नो देवी प्रचोदयात्। वन्दे पद्मकरं प्रसन्नवदनं सौभाग्यदं भाग्यदं हस्ताभ्यं भयप्रदं मणिगणे तारापीठभूषितं भक्ताभीष्टफलप्रदं हरिहर ब्रह्मादिविसेवितं पार्श्वे पङ्कजसङ्घपद्मनिधिभिः युक्तं सदा शक्तिभिः लक्ष्मीखिलसमुद्रलालतनया श्रीरङ्गधामेश्वरी दासीभूतो समस्तविपरितं लोकैकदीपाङ्कुरं श्रीमनबन्धकटाक्षरवधोतिमुखब्रह्मेन्द्रगङ्गाधरा तं प्रलग्नकुटुम्बिरां सरसितं वन्दे मुकुन्दप्रियं। जयतु जयतु लक्ष्मी लक्ष्मणालङ्कृताङ्गिं जयतु जयतु पद्मा पद्मा सद्माभिवन्द्या जयतु जयतु विद्या विष्णुमामाङ्क संस्था जयतु जयतु समेतं सर्वसम्पदं करे श्री। ओं शरणागतदीनार्थं सर्वमङ्गलमाङ्गल्ये श्री सर्वादर्शादिके शरणे त्र्यम्बके गौरी नारायण नमस्ते। श्री सदे नक्षत्रत्न पुरद्रे भस्म नक्षत्राणि रूपसजातं ईश्वरीशाणं विषाणं सर्वविषाणं कमलाय स्वाहा। इदं कमलाय श्रीं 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 कमलाय स्वाहा। इदं कमलाय ततः कालीपूजायं विनियोगः। अस्य श्री दक्षिणकालिका मन्त्रस्य भैरवऋषिः ऊष्टिकछन्दः दक्षिणकालिका देवता ह्रीं बीजं हुं शक्तिः दक्षिणकालिकान्यास विनियोगः। ॐ दीर्घाङ्गी विगतम्बरां सदाशिवां राघं त्रिनेत्रपरं कर्णालम्बितमहालजुग्मभैरं मुण्डसदामालिनीं वामाधोर्धं कराम्बुजनरशिरः खड्गं च सत्यकरे नानाभीतिविमुक्तकेशनितया वन्दे सदा कालिकम्। ॐ क्रीं क्रीं क्लीं ह्रीं ह्रीं ॐ हुं दक्षिणकालिके क्रीं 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 ह्रीं ह्रीं हुं हुं स्वाहा। ॐ दक्षिणकालिकाय स्वाहा। हुमो काटोच सुमित्राबा हुमो काटोच। स्वाहा। इदं दक्षिणकालिकाय ॐ दक्षिणकालिकाय स्वाहा। इदं दक्षिणकालिकाय ॐ दक्षिणकालिकाय स्वाहा। इदं दक्षिणकालिकाय। ॐ अस्य श्री छिन्नमस्तामन्त्रस्य भैरवऋषिः सम्राट् छन्दः छिन्नमस्ता देवता ओङ्कारद्वयबीजं स्वाहा शक्ति ममाभीष्टसिद्धये विनियोगः। दक्षे चातिशिता विमुक्ता चिगुराः तस्य तथा खर्परो हस्ताभ्यं वदति रजगुणभजा नाम्नां दिशा वर्णनी दिव्या छिनकबन्धन्तोपतत सृगधारा पिबन्ति मुदा नागाबन्धशिरमणिर्मनुविधा जयं सदा सहस्रैः। ॐ वैराजाय विद्महे शिरस्ताय धीमहि तन्नो देवी प्रचोदयात्। प्रत्यालिलपदा कवतविगलदत्तं दिवन्ति मुदः सैषाया प्रलय समस्तभवनं भक्तुं क्षमतावस्य शक्तिः सापि परात्परा भगवता नाम्नोपराधाकिनी ध्येयां ध्यानपरैः सदा सविनयं भक्ते सम्भूतिप्रदा लाभं शीघ्रारविन्दं तनुपरी विलिखिनं मण्डलं तन्नरस्मै संसारं शिरसारात् कृपलधरणी धर्मकामार्थदात्रि तस्मिन् मध्ये विभागहृदयम् आदनधरं छिन्नमस्ता प्रशस्तं तं वन्दे छिन्नमस्ता शमनभयहरं। योगिनं योगरुद्रं ओम जिं ओम श्रीं ह्रीं क्लीं ऐं भद्रदेवता वैरोचनाय ओम हं फट् स्वाहा ओम छिन्नमस्ताय स्वाहा इदं छिन्नमस्ताय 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 ततः धूमावतिविदायं विनियोगः ओम अस्य श्री धूमावती मंत्रस्य श्रीपरादुलसी निवृत्तछन्दः श्री धूमावती देवता धूम बीजं ह्रीं शक्तिः क्रीं क्लीं क्लेकं श्री धूमावती विदायं विनियोगः प्रातर्जासकुमारी कुसुमकलिकया जापमाला जपन्ति मध्याह्ने पूर्णरूपा विकसितवदना चारुनेत्राविसायं सन्ध्यायं मृदरूपा गणितकृतजुगा मुण्डमालं महती सा देवी देवदेवी त्रिभुवनजननी कालिका पातु यस्मात् टं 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 ता प्रकरटं मटमानाटकण्ठं वहन्ति स्वे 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 स्वारकाराटकटकतिकदासानादसङ्गता भीमा लोकमुण्डाक्रमाणामलहलहलोकोलोलाक्रमाचो हरचम्बन्दी चन्दमुण्डं मटमटमटिते चर्वयन्ति पुरातु वामकर्णे मृगं प्रलयं परिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं बलविकटगलता जुटके मुण्डमालां स्कन्धे कृत्वा रगेन्द्रध्वजनिकरजितं ब्रह्मकलकारवारो संहारे धारयन्ति मम रघुवयं भद्रतः भद्रकाली ओम देव धूमावती स्वाहा इदं धूमावती ओम धूमावती स्वाहा इदं धूमावती ओम धूमावती स्वाहा इदं धूमावती धूमावती स्वाहा इदं धूमावती ओम धूमावती स्वाहा इदं धूमावती ओम धूमावती स्वाहा इदं धूमावती ओम धूमावती स्वाहा इदं धूमावती ततः त्रिपुरसुन्दरी पूजायं विनियोगः। রিয়েল ভুবন ভুবনেশ্বর রিয়েল ধূমাবতী ভুবনেশ্বর ଅଛନ୍ତି। ଛିନ୍ନମସ୍ତା ବ୍ରହ୍ମପୁର ଅଛି, ପୁରୀ ବୁଲିବାକୁ ଯାଇଛନ୍ତି। କମଳା ବିମଳା ସେଇଟା ଅଛନ୍ତି। आपण जाऊ पोहोचत। छन्दः त्रिपुरभैरवी देवता वाग्भवबीजं सात्विकशक्तिः कामाराधायं गिलिकं भवाजिजवानस्तमवाविष्टसिद्धये त्रिपुरसुन्दरी भैरवी पूजाकर्मणि विनियोगः। ॐ ब्रह्मादयः स्मृतिशतैरभिषिक्मरूपा जानन्ति जगदधीमरतीमूर्तिं तस्मादयं कुचलतां रवकुङ्कुमाभं शूलं सुमसकलवाङ्मयं मातृहृतं हं हंसहि हंसकरं हंसहि ॐ त्रिपुराय विद्महे भैरव धीमहि तन्नो देवी प्रचोदयात्। सद्या समदतं सहस्रदिवाकराभां विद्याख्यसूत्रं वरदाभयशिरास्तं नेत्रत्रयी त्रिविरलं कृतवस्त्रं पद्मः अङ्गारं मारुतिरं त्रिपुरे भजामः। ॐ त्रिपुरसुन्दरी स्वाहा इदं त्रिपुरसुन्दरी श्रीं त्रिपुरसुन्दरी स्वाहा इदं त्रिपुरसुन्दरी ॐ त्रिपुरसुन्दरी स्वाहा इदं त्रिपुरसुन्दरी ॐ त्रिपुरसुन्दरी स्वाहा इदं त्रिपुरसुन्दरी ॐ त्रिपुरसुन्दरी स्वाहा इदं त्रिपुरसुन्दरी तदा ॐ दुर्गा देवी मंत्रस्य नारद ऋषिः गायत्री छन्दः दुर्गा देवता दुर्गाद्वितय विनियोगः। ॐ सिंहस्था शशिशिखरमरकतो रक्षैः चतुर्भिः भुजैः शङ्खं चक्रधनुशराश्च दधती नेत्रैस्त्रिभिः शोभिता अमोघाङ्गदहारकङ्गणरणद काञ्चिगुणानुपुरा दुर्गा दुर्गतिहारे भवतु नो तत्र रसतो कुण्डला। ॐ ह्रीं क्लीं दुर्गाय नमः। ॐ पुष्पधूपमध्ये आभरणजाय मुजारितसिद्धिमे देहि शरणागतपालिके भक्त्या समर्पये तुभ्यम् इदमाचरणम्। तदा ॐ भद्रं सति तदा दण्डं खड्गपाशं धजगदा त्रिशूलं पद्मचक्रे वायुधानाथपदये ॐ काराग्राभं गडाक्ष रविकुलभयवा मोळीतनेतुरेखा।